आरब्धवान्। नमो नमः नमिता महोदय, काव्या महोदय। अद्य अ, चतुष्पञ्चाश प्रसङ्गः, धन्तेरस् पर्वणस्य शुभाशयाः। धन्वन्तरि अ, देवता उपरि अद्य अम्, उत्सवः अस्ति। अतः अहं चित्रस्य वर्णनं कुरु क्रीडायां तस्य चित्रमपि योजितवान्। अतः अद्य चित्रस्य वर्णनं कुरु अनन्तरं नमितायाः माता आगमिष्यति। तदनन्तरं तुलुनाडोः क्षेत्रपालकाः विषये काव्या महोदय वदति अथवा वदिष्यति। तदनन्तरम् अग्रे किं भविष्यति, क्रीडा, अन्तिमे शब्दस्य उपयोगं कुरु इति। तर्हि आरम्भं कुर्मः। कः प्रथमं गन्तुम् इच्छति? दृश्यते वा? आमां दृश्यते। आम्। अहं त्रयः चित्रस्य उपरि वर्णनं करोमि। एतत् चित्रं हनुमतः अस्ति। आम्। सः आकाशे विहारं करोति। विहारं वा? Actually, it is turned like आम् this. आम्। So, okay. हा। विहारं करोति हम्म, अथवा उड्डनं करोति, like he's flying. हम्म, तस्य हस्ते एकं गदा अस्ति। हम्म, सः भीषण भीषण भीषणम् इति भीषणदृश्यं भीषणदृश्यते, भीषण अवतारं धारयति। ओके। आम्। आकाशे बहूनि क्लौड्स् सन्ति। क्लौड्स् मेघाः। मेघाः सन्ति। हम्म, अस्तु, काव्या महोदय। आम्, अहं चतुर्थः चित्रस्य उपरि वदामि। अस्तु। तत्र उल्का एव खलु? उल्का उल्का। उल्काः सन्ति। उल्काः इत्युक्ते अस्मिन् चित्रे क्राकर्स् इति वा? आम् आम्। आम्। उल्काः इत्युक्ते आङ्ग्लभाषायां क्राकर्स् इति वदन्ति। वयं सनातनधर्मे दीपावलिसमये उल्काः ज्वलन्ति। इदानीं तत्सर्वं किं पोल्यूशन् इत्युक्ते किम्? प्रदूषणं। प्रदूषणम् इति सर्वं वदन्ति, किन्तु अहमपि तत् अग्री करोमि। किन्तु उल्काः ज्वलितुमपि आवश्यकमस्ति। आवश्यकं नास्ति। अहम् उल्काः न ज्वलामि, किन्तु कारणं किम् इत्युक्ते भाद्रपदमासस्य कृष्णपक्षे पितृपक्षाः प्रारम्भं भवति। पितृपक्षे अस्माकं पितरः सर्वं अस्माकं द्रष्टुं सेवा सर्वं स्वीकर्तुम् आगच्छन्ति। तेभ्यं मार्गं दातुम् उल्काः ज्वलन्ति इति कथा अस्ति। किन्तु अहम् उल्का न ज्वलामि, अहम् अगेन्स्ट् उल्का अस्मि। अस्तु। अहं श्वः तावदेव। उल्का क्रेतुमेव गमिष्यामि। क्रीणातुमेव। अहमपि उल्काः अस्माकं न। ओ एवं वा? अहं द्वितीयचित्रं चिनोमि। अत्र पूर्वकाले ब्रिटिश् समये वर्णितं चित्रम् अस्ति।
तत्र द्रष्टुं शक्यते उल्काः सन्ति तत्समये अपि आसन् इति बहु जनाः चिन्तयन्ति उल्काः पूर्वकाले नासीत् न्यायालये अपि कोऽपि वदन्ति रामायणस्य समये नासीत् इति परन्तु सत्यं यदि वयं रसायनशास्त्रं किञ्चित् वयं यदि वयं पश्चामः चेत् सोरि द्रक्ष्यामः चेत् इफ् वी विल् सी इट् तत्र केमिकल्स् अतः रसायन विषये बहु चर्चा सन्ति तत्र उल्का विषये अपि अस्ति उल्का पूर्वकाले यथा काव्या महोदय उक्तवती पितृजनाः मार्गदर्शनं कारणार्थं करणीयम् इति मम गृहे शास्त्ररूपं करणीयम् इति उक्तमस्ति तद्विहाय दीपावली समये अलक्ष्मी दूरं करणीयम् इति कारणेन what is oil oil किं तैलं शरीरे apply what is apply लेपनं करणीयं तदनन्तरं प्रातःकाले विस्फोटकाः ज्वालनीयं what is it प्रज्वलनं करणीयं अस्तु तदेव अन्य कोऽपि नास्ति अतः अग्रे गच्छामः नमितायाः निमित्ताः अहं कॉल करिष्यामि आह्वानं नमस्ते सः वरुण महोदयः सा काव्या भगिनी कुत्र मुखं न अहं पश्यामि वीडियो चालनं कुरु काव्या भगिनी वीडियो चालनं कर्तुं शक्नोति वा आम् एकनिमिषम् हेलो नमो नमः नमस्कारः हरि ओम् सर्वेभ्यः नमस्कारः मम नाम वीणा अहं संस्कृतशिक्षिका अपि च अध्यात्मग्रन्थ उपन्यासकी अस्मि आध्यात्मिकसत्सङ्गमपि चालयामि अस्मिन् दिने अहं दीपावली उत्सवविषये किञ्चित् वक्तुम् इच्छामि दीपावली उत्सवः अर्थात् नामकं पर्व भारते अतीव महत्त्वं वहति तमसोमा ज्योतिर्गमय इति उपनिषत् वाक्यं सर्वे जानन्ति किल अस्मान् अज्ञानान्धकारात् प्रकाशपर्यन्तं नीयमानः उत्सवः एव दीपावली उत्सवः आसीत् हिमाचलपर्यन्तं विना भेदभावेन
सर्वैः जनैः सह अपि च स्वबन्धुबान्धवैः सह आचर्यते एषः उत्सवः। 5 दिनपर्यन्तम् एषः उत्सवः चलति। आगच्छन्तु पश्यामः। प्रथमदिवसे अर्थात् आश्वयुज बहुल त्रयोदश्यां धनचतुर्दशी धनतेरस् इति उच्यते। रात्रौ त्रयोदश्यां रात्रौ भाण्डे जलं पूरयित्वा जनाः अभ्यञ्जनं कुर्वन्ति। द्वितीयदिवसे नरकचतुर्दशी। केचन जनाः प्रभातसमये तैलाभ्यञ्जन स्नानं कृत्वा नूतनवस्त्रं धारयित्वा देवतापूजां कुर्वन्ति। बालैः विविधाः स्फोटाः विस्फोट्यन्ते। मधुरखाद्यानि भक्ष्यानि परस्परविनिमयं कुर्वन्ति जनाः। नरकासुरसंहारकथां यूयं सर्वे जानन्ति। श्रीकृष्णः नरकासुरसंहारं कृतवान्, परन्तु अहम् अस्मिन् विषये साङ्केतिक अर्थं वक्तुम् इच्छामि। नरक इत्युक्ते अज्ञान, पीडा, वेदना, तमस् इत्यादि। चतुर्दशी अर्थात् विद्या पर्यायवाची अपरं नाम अस्ति। 6 वेदाङ्गाः, चतुर्वेदाः। 6 वेदाङ्गाः के जानन्ति वा? षड्वेदाङ्गाः सन्ति खलु? हा, व्याकरणकल्प शिक्षा, समीचीनं। निरुक्त, राइट, ज्योतिषं, हाँ छन्दस्, हाँ, अपरं कल्प। हाँ कल्प, कल्पसूत्र, शिक्षा व्याकरण छन्दस् ज्योतिष निरुक्त कल्प। बहु समीचीनं उक्तवान् भवान्, सम्यक् अस्ति। सन्तोषः। 6 वेदाङ्गः, चतुर्वेदाः ऋक् यजुः साम अथर्व 10 अभवत्। तदनन्तरे धर्मशास्त्र, तर्कशास्त्र, मीमांसा अपि च पुराण सर्वम् आहत्य 14। एतां 14 विद्यां नरकासुरः अपहरति। सर्वत्र अज्ञानान्धकारः आगच्छति, अर्थात् प्रसरति। तदनन्तरे श्रीकृष्णः अवतारं कृत्वा नरकम् अर्थात् अज्ञानं संहरति, विद्याप्रसारं करोति च। ज्ञानसङ्केतार्थं ततः प्रभृति दीपज्वालनपद्धतिः आगता इति भाषितुं शक्यते। अतः नरकचतुर्दशी साङ्केतिक अर्थं। बाह्यार्थे नरकासुरसंहारः सर्वे जानन्ति। तदनन्तरे चतुर्थदिवसे अमावास्या पूजा, लक्ष्मी पूजा। तैले लक्ष्मी जले गंगा इति उक्तिः अस्ति। तैललेपने लक्ष्मीकटाक्षः, गंगा स्नानेन अर्थात् उष्णजलस्नानेन गंगायाः करुणा उभयमपि लभ्यते। वणिक् महोदयानां कृते लक्ष्मीपूजा अतीव महत्त्वं भवति। तदनन्तरे चतुर्थदिवसे बलिप्रतिप्रदा अथवा बलिपाड्य। सर्वे बलिकथां जानन्ति, पुनरेकवारं वक्तुम् अनावश्यकम् इति अहं मन्ये। पञ्चमदिवसे भ्रातृभोजन अथवा अक्कनतदिगे भावनबिदिगे कन्नड भाषायाम् उच्यते।
नवविवाहित दम्पत्योः सत्कारसमारम्भः अपि च भगिनीगृहे भ्रातृभोजन सर्वमपि चलति। सर्वत्र भासो भासः अर्थात् प्रकाशः एव प्रकाशः, आनन्दोत्सवः दीपावली उत्सवः। वक्तुम् अनेकाः विषयाः सन्ति, परन्तु इदमेव पर्याप्तम् इति अहं मन्ये। लघुरूपेण उक्तवती अहं। वरुण् महोदयः सप्ताहे सम्यक् खलु वृन्दं चालयति। सर्वे एकवारं सप्ताहे आगत्य भागं स्वीकुर्वन्ति। अनेकान् विषयान् ज्ञातुं शक्यते। अत्र संस्कृतभाषायाम् एव सम्भाषणं कुर्वन्ति। अतः संस्कृतभाषा अतीव सुलभा, सरला, सुन्दरा अस्ति। यस् यस् यस्, सुलभा, सुन्दरा, सरला अस्ति। सम्भाषितुं शक्यते सर्वैः। प्रयत्नं सर्वे कुर्वन्तु। अतः संस्कृतभाषायां सम्भाषणं कुर्वन्तु इति गीतमेकं गातुम् अहम् इच्छामि। अस्तु महोदय। संस्कृतेन सम्भाषणं कुरु। सर्वे जानन्ति वा? न, परन्तु अहं प्रायशः मार्जालस्य मुखं दृष्टं, नाम नाटकपुस्तके दृष्टवान्, परन्तु तद् अहं न जानामि कथं गातुं शक्यते इति, परन्तु प्रायशः अधुना अहं जानामि। ओहो, कन्नडभाषायां ट्यून् अस्ति। नीरिनल्लि अलेय उंगुरा। श्रुतवन्तः अथवा श्रुतवत्या अहं न जानामि, परन्तु अहमेव इदं ट्यून् स्थापितवती। संस्कृतेन सम्भाषणं कुरु, जीवनस्य परिवर्तनं कुरु। यत्र यत्र गच्छसि पश्य तत्र संस्कृतं, संस्कृतेः संरक्षणं कुरु। संस्कृतेन सम्भाषणं कुरु। जीवनस्य लक्ष्यमस्ति किम्? जीवनस्य लक्ष्यमेव संस्कृतस्य वर्धनम्। स्फूर्तिरस्ति तत्र प्रीतिरस्ति, स्फूर्तिरस्ति तत्र प्रीतिरस्ति संस्कृतस्य वर्धने। जिजीविषाम संस्कृताय, रक्षयाम संस्कृतिं, समर्पयाम संस्कृताय जीवनम्। संस्कृतेन सम्भाषणं कुरु, जीवनस्य परिवर्तनं कुरु। यत्र यत्र गच्छसि पश्य तत्र संस्कृतं, संस्कृतेः संरक्षणं कुरु। संस्कृतेन सम्भाषणं कुरु। सम्यक् अस्ति महोदय। सम्यक् अस्ति। अग्रिमशनिवासरे अपि आगच्छ। अग्रिमशनिवासरे अपि आगच्छतु। अष्टवादने एव अहम् आगतवती। आध्यात्मिकसत्सङ्गम् अहं चालयामि इति उक्तवती किल। विवेकचूडामणि, शङ्कराचार्यस्य विवेकचूडामणि तदपि अष्टवादने एव वा? 5वादनतः 7वादनपर्यन्तं, परन्तु 15-20 निमेषाः अपि अधिकं भवति। तदनन्तरे त्रिचक्रवाहनं गृहीत्वा गृहम् आगमनम् 8वादनपर्यन्तं भवति। अतः आगमिष्यामि, चिन्ता मास्तु, आगमिष्यामि। 15 निमेषपर्यन्तम् अनेक विषयान् अहं वदामि। सु अवकाशः अहं प्राप्तवती, तदर्थं धन्यवादः।
यूयं सर्वे श्रुतवन्तः श्रुतवत्यः पुनरेकवारं धन्यवादः। पुनः मिलामः, चिन्ता मास्तु। धन्योऽस्मि महोदय। हरि ओम्। हरि ओम्। अहं विरमितुम् इच्छामि, गृहकार्यम् अस्ति। आम् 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 महोदय, अस्तु। हरि ओम्, हरि ओम्। धन्यवादः। काव्या महोदय, मञ्चः भवत्याः एव। किमर्थम्? गतवती। किमर्थम् एषः विषयः तुलुनाडोः क्षेत्रपालकः? सा तुलुनाडु क्षेत्रीय निवासिनी ओ ऐ सी अहं किञ्चित् एव लिखितवती, समयं न मिलितं, तत् कारणात् अहं चिन्तितवती पञ्जुर्ली तथा गुलिगा उभौ उपरि वदिष्यामि इति, किन्तु केवलं पञ्जुर्ली उपरि एव संस्कृत ट्रान्स्लेशन् कृत्वा लिखितवती। अस्तु महोदय। इदानीं एकनिमिषम्। यदि भवती इच्छति चेत् अग्रिमशनिवासरे यत् अद्य न वक्तुं शक्तवती तद् अग्रिमशनिवासरे वक्तुं शक्नोति भवती, यदि इच्छति चेत्। आम्, अस्तु अस्तु, अहं प्रयत्नं करोमि, अहं वदिष्यामि। अस्तु महोदय। अस्तु, अहं प्रारम्भं करोमि। वयं सर्वे कान्तारा इति एकं चलनचित्रं दृष्टवन्तः। यदि च न दृष्टवन्तः तथापि तद्विषये श्रुतवन्तः इति अहं मन्ये। अतः एव अद्य अहम् अस्य विषयस्य किं चयनं कृतवती। विषयः अस्ति तुलुनाडु प्रदेशस्य क्षेत्रपालकाः, तुलुनाडोः क्षेत्रपालकाः इति। किन्तु अहम् अद्य केवलं क्षेत्रपालकः उपरि वदिष्यामि। तत् अत्र प्लूरल् अस्ति, बहुवचनम् अस्ति। आम्, तुलुनाडु अस्माकं कर्णाटकराज्यस्य एकं विशिष्टं तथा बहु साम्प्रदायसमृद्धं क्षेत्रमस्ति। अत्र दैवाराधनम् अत्यन्तं विशेषं दृश्यते। उडुपि तथा दक्षिणकन्नड अथवा मङ्गलूरुनगरयोः प्रदेशः तुलुनाडु इति प्रसिद्धः। अत्र बहवः जनाः तुलुभाषां वदन्ति। अहमपि उडुपीतः एव अस्मि, किन्तु अहं तुलु न वदामि। अहं कुन्दापुरतः अस्मि, तत् कारणात् अहं कुन्दापुरकन्नड वदामि केवलम्। आम्, अतः एव तुलुनाडु इति नाम प्राप्तम् अस्मिन् क्षेत्रे। इदानीं देवेषु किञ्चित् जानीमः। प्रथमं तु दैवाः शिवस्य गणाः। गणाः इत्युक्ते अटेण्डेण्ट्स् इति आङ्ग्लभाषायां वक्तुं शक्यते। अद्य वयं कान्तारा इत्यस्य चलनचित्रस्य कारणेन इतः अपि प्रसिद्धान् दैवाः जानीमः। तस्य नाम पञ्जुर्लिः। वयं सर्वे स्मरन्तः इति अहं मन्ये। पञ्जुर्लिः कः अस्ति? पञ्जुर्लिः, तस्य कथा किम् इति अहम् इदानीं वदामि, शृण्मः। बहु पूर्वे यदा भूमण्डले ब्रह्माण्डसागरे निमग्ना आसीत्, तदा भूमौ गाढः अन्धकारः आसीत्, तथा भूमिः अदृश्यमभवत्। तदा नारायणः तु भूम्याः रक्षकः। सः जगत्रक्षकः, भूमेः रक्षकः सन् वराहावतारं स्वीकृत्य भूमिम् अन्वेष्टुं ब्रह्माण्डसागरे सः निमग्नः। सः वराहः भूमेः उद्धाराय महत् परिश्रमम् अकरोत्। भूमिम् उद्धृत्य सः तस्य शरीरेण एकः स्वेदबिन्दुः भूम्याम् अपतत्। सः बिन्दुः एव वराहरूपं स्वीकृत्य विष्णोः शक्तिः तथा भूदेव्याः कृपां च प्राप्तवान्।
सः वनानां रक्षणं जनानां सहायं च अकरोत् किन्तु सः देवः न केवलं दैवः डेमिगाड् अस्ति तस्य क्रोधः कदाचित् निग्रहितुं कठिनः आसीत् एकदा सः जनान् पीडयन् भयमुत्पादयत् तदा देवाः तं शिवाय निवेदयामासुः शिवः पञ्जुर्लिं दृष्ट्वा अवदत् त्वं विष्णोः अंशः विष्णोः शक्तिः त्वयि अस्ति धर्मपालनं करणीयम् अद्यतः त्वं मम गणः भूत्वा क्षेत्रपालकः भव क्षेत्रस्य रक्षकः न्यायाधीशः च भूत्वा जनान् पालय इति आशीर्वादं दत्तवान् ततः परं पञ्जुर्लिः तुळुनाडोः क्षेत्रपालकः भूत्वा अद्यापि जनरक्षणं करोति अत्र जनाः न्यायार्थं कष्टपरिहारणार्थं पञ्जुर्लिम् आराधयन्ति सः न्यायस्य दाता जनानां रक्षकः च अस्ति तावदेव सम्यक् आसीत् महोदय। अहं बहु विषयानि अधुना एव ज्ञातवान्। यथा पञ्जुर्ली शिवस्य गण इति, एतदहं न ज्ञातवान् पूर्वं, परन्तु आम् अधुना तदेव विशिष्टं सः विष्णोः अंशः किन्तु परन्तु शिवस्य ओ गणः सम्यक् महोदय। सर्वे शैविजं वैष्णविजम् इति कोलाहलं सर्वं करोति परन्तु किन्तु उदाहरणमस्ति अत्र आम् अत्र सङ्गं सङ्गं योगम् अस्ति। शिवः एव विष्णोः उत्तमभक्तः इति अस्माकं कन्नडभाषायाम् एकं गीतमपि अस्ति चन्द्रचूड इति तत्र आगच्छति ಕೊರಳಲಿ ಭಸ್ಮ ರುದ್ರಾಕ್ಷ ಧರಿಸಿದ ಪರಮ ವೈಷ್ಣವನು ನೀನೆ इति इत्युक्ते त्वं परम वैष्णव अस्ति यु आर् द बेस्ट अमंग्स् द वैष्णवास् who wears रुद्राक्ष and विभूति शिव एव तदा एव रामायणे रामः श्रीरामः शिवलिङ्गस्य प्रार्थना करोति खलु। इट्स् लैक् अ सैकल् वृत्तमेव। there is also a story हनुमन्तः शिवस्य अवतारम् इति अपि अस्तु अग्रे गच्छामः। अग्रे किं भविष्यति? मूषकः मार्जालम् अग्रे नयति। कथा रचयतु। चित्रं बहु हास्यास्पदमस्ति विचित्रमपि अस्ति मूषकः मार्जालम् अग्रे नयति अहं किञ्चित् समयं ददामि तदनन्तरं प्रयासं कुर्मः। अहं वदामि प्रयासं करोतु महोदय। अग्रे अग्रे नीत्वा नीत्वा इस् इट् रैट् या एकस्य एकात् पर्वतात् अधो अधः पुष् करोति पर्वतस्य अधो पर्वतात् अधोः पञ्चमी वा? फ्रॉम् द माउंटेन ओ पुष् करोति पुष् इत्युक्ते पुष् अहं दृष्ट्वा वदामि। निष्कासयति थ्रोस् बट् पुष् अहं किम् इति अहं दृष्ट्वा वदामि। अस्तु
काव्य महोदय? अहं चिन्तितवती नीत्वा नीत्वा श्वानस्य गृहं गच्छति। श्वानः तत्र इत्युक्ते डाग्. डाग् ओके डाग् आम् तत्र श्वानस्य प्रति तस्य मांसं ददाति। तदपि बिट्रेयल् एव। बिट्रेयल् इत्युक्ते वञ्चनं। वञ्चनम्. अस्तु, अहं चिन्तितवान् मूषकः लक्ष्यं प्रति नयति, तदनन्तरं पृच्छति मम कृते धनं ददातु, अहं भवान् अत्र नेतुं कष्टं स्वीकृतवान्। तदा मार्जालः वदति अहं भवतः जीवनं समीचीनं सम्यक् अस्ति इति रिवार्ड् इति स्वीकरोतु। रिवार्ड् इत्युक्ते किम्? पारितोषिकं प्रैस् पारितोषिकं. No, not this is not prize, this is payment. No, what is payment? वेतन. ओके अथवा अन्य शब्दम् अस्ति चेत्, शब्दः अस्ति चेत् वेतनप्रदान, वेतन धन समर्पण रूपेण स्वीकरोतु इति। अवगतं वा अहं किं वक्तुम् इच्छामि इति? न अवगतम्। आमाम् अहम् अवगतवती। भवतः जीवनं सम्यक् अस्ति अधुना पर्यन्तम्, अहं न खादितवान्, अतः तदेव वेतन रूपेण स्वीकरोतु इति। ओके ओके गॉट इट। अस्तु, अग्रे गच्छामः, जनाः नास्ति तत्र। अस्तु, उल्का। त्रीणि वाक्यानि रचयित्वा प्रयासं करोतु। काव्य भगिनी वदतु। अहं न जानामि। अहं लिखितवती एक्चुअली। तत्कारणेन एव अहं पूर्वमेव प्रसारणं कृतवान् अस्मिन् विषये। यदि जनाः लिखितुं प्रयत्नं कर्तुम् इच्छन्ति चेत् तदपि कर्तुं शक्नुवन्ति। वदतु महोदय। ओके दीपावली उत्सवः समये सर्वत्र उल्कायाः उज्ज्वलः दृश्यते। मीन्स् लाइक उल्कास् ब्राइटनेस और देन बालकाः बालिकाः च प्रज्वालकायाः मीन्स् फायर क्रैकर्स प्रज्वालकायाः उल्कां दृष्ट्वा आनन्दम् अनुभवन्ति। अयोध्यानगरे रामस्य प्रत्यागमनसमये जनाः उत्साहेन दीपान् प्रज्वलितुं कृतवन्तः। सर्वत्र दीपानाम् उल्का शोभिता। सम्यक् महोदय। काव्य भगिनी ट्राई करोतु। अहं प्रिपेर्ड् नास्मि। अहं चिन्तितवती लिखामि इति, किन्तु अहं विस्मृतवती पूर्णतया।
अहमपि किञ्चित् न लिखितवान्, अहं प्रयत्नं करोमि। यदा विद्युत् गृहविद्युत् नास्ति चेत् अहं सङ्गणकस्य उल्का उपयोगं करोमि। पूर्वकाले भीषणसरटाः भूगोलस्य भ्रमणं कुर्वन्ति, परन्तु विशाल उल्काकारणेन केचन जनाः वदन्ति ते मृतः प्राप्तवन्तः इति। अहं श्वः उल्कायां अहं श्वः शालिनी क्षेत्रं गत्वा उल्का अथवा प्रज्वालकाः क्रीणातुं गमिष्यामि। काव्यमहोदय, अधुना प्रयत्नं करोतु। इदानीं वरुण महोदयः उल्कायाः उपरि वदतु इति प्रथमवाक्यं वा? अस्मिन् पुटे उल्का इति शब्दम् अहं द्रष्टुं शक्नोमि। द्वितीयवाक्यम् अभवत् वा? वरुण महोदयः उल्कायाः उपरि तथा नमिता भगिनी अपि उल्कायाः उपरि बहु सम्यक् उक्तवती। अहं मम गृहस्य समीपे कोऽपि इदानीम् उल्कानां ज्वलनं कृतवन्तः। आम्, अहम् अहम् उल्कां न इच्छामि। काव्या भगिनी वेरी स्मार्ट। लेजी आल्सो मीन्स स्मार्ट। लेजी इत्युक्ते संस्कृते किम्? आलस्याः आलसी। दट् इस् हिन्दी। आलस्यः एव इति अहम् अपि चिन्तयामि। अस्तु, अत्र एव स्थापयामः। अद्य जनाः 3 जनाः एव, अतः शीघ्रमेव समाप्तः वयं प्राप्तवन्तः। अग्रिमशनिवासरे पुनर्मिलामः। शुभदीपावली, शुभरात्रि। शुभरात्रि। दीपावली, पुनर्मिलामः। शुभरात्रि।